नमस्ते, मम नाम रम्या कामत्। अहम् एकां कथां वदामि। मूर्खः कृपणः, चतुरः नाविकः। कश्चन ग्रामः अस्ति। ग्रामे एकः कृपणः वसति। सः कस्मै अपि कदापि किमपि न ददाति। एकदा सः अन्यं ग्रामं गच्छति। मार्गे एका नदी अस्ति। तत्र एका नौका अस्ति। नाविकः अपि तत्र अस्ति। कृपणः नौकायाम् उपविशति। यदा नौका किञ्चित् दूरं गच्छति तदा प्रकृतिविकोपः भवति। वायुः वेगेन वहति। नौकायाः आन्दोलनं भवति। एतस्मात् कृपणः भीतः भवति। भीतः कृपणः नद्यां पतति। सः तरणं न जानाति। अतः सः उच्चैः आक्रोशं करोति, रक्षतु रक्षतु इति। तदा नाविकः वदति, भोः शीघ्रं हस्तं ददातु इति। किन्तु एषः तु महाकृपणः। सः कदापि किमपि न ददाति। स्वस्य हस्तमपि न ददाति। तद्दृष्ट्वा नाविकः चिन्तयति, एषः मूर्खः इति। सः उपायेन वदति, मम हस्तं स्वीकरोतु इति। स्वीकरोतु इति श्रुत्वा कृपणः झटिति हस्तद्वयेन नाविकस्य हस्तं गृह्णाति। नौकायाः अन्तः आगच्छति च। एवं चतुरः नाविकः मूर्खस्य कृपणस्य जीवं रक्षति। नाविकस्य चातुर्यं श्लाघनीयम्। धन्यवादः।